गङ्गातरङ्गरमणीयजटाकलापम् गौरीनिरन्तरविभूषितवामभागम् नारायणप्रियमनङ्गमदापहारम् वाराणसीपुरपतिं भज विश्वनाथम् वाचामगोचरमनेकगुणस्वरूपम् वागीश विष्णुसुरसेवितपादपीठम् वामेन विग्रहवरेण कलत्रवन्तम् वाराणसीपुरपतिं भज विश्वनाथम् भूतादिपं भुजगभूषणभूषिताङ्गम् व्याघ्राञ्जिनाम्बरधरं जटिलं त्रिनेत्रम् पाशाङ्कुशाभयवरप्रदशूलपाणिम् वाराणसीपुरपतिं भज विश्वनाथम् सीतांशुशोभितकिरीटविराजमानम् फालेक्षणतालविशोषितपञ्चबाणम् नागादिपरचितबासुरकर्णपूरम् वाराणसीपुरपतिं भज विश्वनाथम् पञ्चाननं दुरितमत्तमतङ्गजानां नागान्तकं धनुजपुङ्गवपुन्नगानां दावानलं मरणशोकजराटवीरां वाराणसीपुरपतिं भज विश्वनाथम् तेजोमयं सगुणनिर्गुणमद्वितीयम् आनन्दकन्दमपराजितमप्रमेयम् नागात्मकं सकलनिष्कलमात्मरूपम् वाराणसीपुरपतिं भज विश्वनाथम् आशां विहाय परिहृत्य परस्य निन्दाम् उपेरतिं च सुनिवार्य मनस्सु मधौतम् आदायुरुत्कमलमध्यगतं परेशम् वाराणसीपुरपतिं भज विश्वनाथम् रागादिदोषरहितस्वजनानुरागम् वैराग्यशान्तिनिलयं गिरिजासहायम् माधुर्यधैर्यसुभगं नरलाभिरामम् वाराणसीपुरपतिं भज विश्वनाथम् वाराणसीपुरपते स्तवनं शिवस्य व्याख्यातम् अष्टकमिदं पठते मनुष्या विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिम् सम्प्राप्य देवनिलये लभते च मोक्षम् विश्वनाथस्तकमिदं पुण्यं यः पठेश शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते।